तस्मिन् समये सः पाण्डे महोदय तर्जितवान् यत् भवान् कथं न करोति तदेव जायमानमस्ति। भवतु एवं उक्तवान् आसम् तत्र निवारणं महतापि अस्ति तं योजयतु। महोदय एक वेबिनार मम महाविद्यालये अपि भवेत्। करोतु। तो पप्पू तस्मिन् विषये किञ्चित् चिन्तनं करणीयमस्ति। अहं तु अत्र नामाङ्कन प्रक्रिया किं किं भवति तस्मिन् कार्ये। आं महोदय, तत्र भविष्यति एव तस्य कृते चिन्तनं वयं कुर्मः एव, सिद्धतामपि कुर्मः। योग विषये एकः वेबिनार भवितुं शक्यते अस्माकं महाविद्यालये अपि। तो अस्मिन् विषये किं किं करणीयं भवति तस्मिन् विषये कुलपति महोदयस्य ये भवति किम् अनुमति? हाँ, एकवारं यतोहि अस्य संस्कृतस्य अस्ति अतएव तेन अनुमतिं तु स्वीकरोतु न्यूनातिन्यूनं। कुलपति महोदय अपि तु वेबिनारस्य सभापति अध्यक्ष भवति। अहम् उक्तवान् अस्मि यत् तत्र पप्पू कुमारः अपि युक्तः अस्ति अनुबन्धरूपेण। तर्हि सः उक्तवान् अहमेव तु तस्मिन् समये विशेषज्ञरूपेण आगतः आसम्। तस्मिन् समये सः तु कुलपतिः तत्र नासीत्, परन्तु सः आगतः आसीत् विशेषज्ञरूपेण। कुत्र महोदयः? दैवासा विश्वविद्यालये, कोल्हान विश्वविद्यालये। साक्षात्कारे वा? गंगाधर पंडा महोदय विशेषज्ञ रूपेण आगतः आसीत्। अस्माकं साक्षात्कारे एव? साक्षात्कार। ओ ते महोदयः आसन्, अहं तु जानामि एव न के आसन् तदा। केवलम् अहं अहं तु केवलम् एकमेव महोदयं जानामि स्म, श्रीप्रकाश पाण्डेय महोदयमेव। यतोहि ये केपि इतोपि आसन् अहं न जानामि स्म। श्रीप्रकाश पाण्डेय आसीत्, गंगाधर पंडा महोदयः। ओ, तर्हि एते महोदयाः एव बहवः प्रश्नाः पृष्टवन्तः एव। यतोहि श्रीप्रकाश पाण्डेय महोदय तु व्याकरणे एव, किन्तु एते महोदय बहवः प्रश्नाः पृष्टवन्तः। अहम् उक्तवान् यत् तत्र पप्पू यादव अस्ति, तर्हि सः उक्तवान् अहमेव तु विशेषज्ञः आसम्, अतएव अहं जानामि। ओ, आद्य मया ज्ञातं यत् ते महोदयाः आसन् मम साक्षात्कारे। मम ज्ञाने पूर्वम् आसीत्, तेन सह मम वार्ता जाता आसीत् यत् सः उक्तवान् यत् अहं गमिष्यामि। अस्तु महोदय। अधुना कुलपति। आम् महोदय। आं महोदय, प्रारम्भं कुर्मः एव। दर्शनशास्त्रस्य अस्मिन् सांख्यकारिका तत्त्वविवेचनवर्गे भवतां सर्वेषां संस्कृतानुरागिणां विद्वज्जनानां गुरूणां च स्वागतं, सर्वेभ्यश्च नमः। अस्य सांख्यकारिका तत्त्वविवेचनवर्गस्य प्रारम्भे अद्य मङ्गलाचरणम् अहम् एव इदानीं करोमि। ॐ अखण्डं सच्चिदानन्दम् अवाङ्मनसगोचरम् आत्मानम् अखिलाधारम्
आश्रयेऽभीष्टसिद्धये लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये श्रीरामचन्द्रं शरणं प्रपद्ये। धन्यवादाः महोदयाः, सर्वेभ्यः नमः। इदानीं आम् इदानीम् अस्य साङ्ख्यकारिका तत्त्वविवेचनवर्गस्य अद्यतनव्याख्याने अहम् अद्यतनव्याख्यानस्य कृते अहम् आचार्यान् महोदयान् सादरं प्रार्थयामि। श्रीमन्तः आचार्याः महोदयाः। शोभनं भवता श्लोकद्वयेन स्तुतिः कृता, परन्तु प्रथमः श्लोकः सम्यक् रूपेण पठितः नास्ति। अखण्डं सच्चिदानन्दम् अवाङ्मनसगोचरम् आत्मानमखिलाधारम् आश्रये इष्टसिद्धये इत्थम्। आम् आम् महोदय, किञ्चित् अशुद्धिः जाता, क्षम्यतां महोदय। जाता आसीत्, भवान् जानाति यत् कथं त्रुटिः जाता आसीत्। वस्तुतः यदा वयं श्लोकं पठामः तस्मिन् समये किं करणीयं? तस्मिन् समये सन्धिविच्छेदादिकं समासविच्छेदादिकं न भवेत्, पूर्णतया आं महोदय तस्य उच्चारणं भवेत्। भवतु सम्भवतः 45 कारिकापर्यन्तं जातमासीत्। वैराग्यात् प्रवृत्तिलयः संसारो भवति इत्यादि। अधुना 44 कारिका अस्ति। एष प्रत्ययसर्गो विपर्ययाशक्तिपुष्टिसिद्धाख्यः गुणवैषम्यविमर्शात् तस्य च भेदास्तु 50। एषः प्रत्ययसर्गः विपर्यय अशक्ति तुष्टि सिद्धाख्यः गुणवैषम्यविमर्शात् तस्य च भेदाः तु 50। अर्थात् एषः प्रत्ययसर्गः विपर्यय अशक्ति तुष्टि सिद्धि सिद्ध्याख्य अर्थात सिद्धियाख्य इति नाम्ना ज्ञातः। आख्य नामधारी नाम्ना यस्य ज्ञानं भवति अभिधेय इति। तर्हि के सन्ति? ते सन्ति विपर्यय अशक्ति तुष्टि सिद्धिश्च। एतानि चत्वारि तस्य भेदरूपेण नामानि सन्ति। एषः कीदृशः अस्ति? एकस्मिन् विषये उक्तमस्ति एषः प्रत्ययसर्गः। सर्गः अर्थात् सर्गस्य प्रसर्गस्य मनसो मन्वन्तराणि च इति मया उक्तमासीत्। पुराणानां लक्षणविषये तत्र सर्गः अर्थात् सृष्टिः। तर्हि सृष्टि सर्ग अर्थात सृष्टि। तर्हि एषः प्रत्ययसर्गः। प्रत्ययः अर्थात बुद्धि। तर्हि बुद्धिसर्गः अर्थात बौद्धिक सर्गः। बुद्धे भव बौद्धिकं बुद्ध्या यस्य ज्ञानं भवति तत् बौद्धिकम् इत्थं बौद्धिक सर्गः इति। बुद्धे प्राबल्यम् अर्थात महतः तत्र वैशिष्ट्यं भवति। तत्र बुद्ध्या या सृष्टिः जायते तर्हि बुद्धिसृष्टिमध्ये चत्वारः विषयाः आगच्छन्ति। एकः अस्ति विपर्ययः, द्वितीयः अस्ति अशक्ति अशक्ति, तृतीयः अस्ति तुष्टि, चतुर्थः अस्ति सिद्धि। इत्थं चत्वारि तत्त्वानि आगच्छन्ति यानि उच्यन्ते यत् एतानि प्रत्ययसर्गे सन्ति। अर्थात्
अर्थात बुद्धेः उत्पन्नतया एते भवन्ति इति। तर्हि बुद्धि सृष्टि इति एतेषामस्ति। पुनश्च अग्रे उक्तमस्ति गुणवैषम्य विमर्दात्। गुणस्य वैषम्य विमर्दात्। विमर्दात् सामान्यरूपेण यदि वयं कथयामः गुणवैषम्य कारणात् अथवा गुणवैषम्यस्य अभिभवात् एकः गुणः अपरं गुणं अधिकतया आच्छन्नं करोति। त्रयोऽपि गुणाः परस्परम् इत्थं कुर्वन्ति यत् अहम् एव उपरि भवेम। ऐसा एव नियमः अस्ति। त्रयोऽपि गुणाः परस्परम् उपरि द्वयोः उपरि अहं भवामि इति सर्वे गुणाः चिन्तयन्ति। एषः एव विषयः अस्ति गुणवैषम्य विमर्दात्। गुणेषु वैषम्यं भवति, किमपि अधिकं किमपि न्यूनं भवति। श्रूयते न वा? श्रूयते महोदय, श्रूयते। श्रूयते? आं महोदय, श्रूयते। कोऽपि किमपि लिखितं नहीं, कोऽपि मध्ये किमपि लिखितवान् आसीत्। सः महोदयः विलम्बेन आगतवान्, अतः लिखितवान्। तर्हि गुण कः? राजुदेवः। अरे तर्हि इत्थं न लिखेत्। वस्तुतः तेन ध्यानभङ्गः जायते। ये आगच्छन्ति आगच्छन्तु, तत्र किमपि लिखन्तु नहि, यतोहि बाधा जायते। अग्रे ये केऽपि आगमिष्यन्ति आगच्छन्तु, परन्तु किमपि लिखन्तु नहि, यतोहि तत्र मम दृष्टिः गच्छति, अहं चिन्तयामि किं लिखितमस्ति। भवतु। तर्हि गुणवैषम्य विमर्दात्, गुणानां वैषम्य कारणात्, अर्थात गुणानां परस्परं वैषम्यं जायते, अतएव सर्वे गुणाः परस्परम् उपरि भवितुमिच्छन्ति। एतस्मात् कारणात् तस्य तु भेदास्तु 50। इत्थम् अस्य अर्थात बौद्धिक सर्गस्य बुद्धिसर्गस्य बुद्धिसृष्टेः 50 भेदाः भवन्ति। अग्रे 50 भेदानां विवरणं भविष्यति, परन्तु अत्र उक्तमस्ति यत् 4 प्रकाराः तत्र जायन्ते बुद्धिसर्गे। तेषां 4 प्रकाराणां मध्ये गुणवैषम्य विमर्दात्, गुणानां वैषम्य कारणात् अग्रे गत्वा 50 भेदाः भवन्ति। 50 भेदाः जायन्ते। अधुना एकैकस्य किमपि विवेचनं पूर्वं भवेत्, तदनन्तरं तस्य ज्ञानं भविष्यति। तत्र प्रथमः अस्ति विपर्ययः। विपर्यय इति शब्दस्य उल्लेखम् अस्माभिः उल्लेखः प्राप्तः अस्ति योगदर्शने। विपर्ययो मिथ्या ज्ञानमतद्रूप प्रतिष्ठमिति। तर्हि तत्र विपर्ययस्य यथा परिभाषा दत्ता अस्ति, सा एव परिभाषा अत्रापि भविष्यति, यतोहि साङ्ख्ययोगौ समानतन्त्री दर्शने स्तः। तर्हि विपर्ययः किं भवति? विपर्ययो मिथ्या ज्ञानं भवति, अर्थात अज्ञान रूपेण, अर्थात मिथ्या यत् ज्ञानं भवति तत् भवति अतद्रूप प्रतिष्ठम्। तद्रूप प्रतिष्ठं न। तस्मिन्नेव विषये बारम्बारम् उच्यते। शुक्तिकायां रजतस्य ज्ञानं, रज्जौ सर्पस्य ज्ञानम्, एतादृशानि ज्ञानानि यानि सन्ति तानि भविष्यन्ति विपर्ययः इति। अस्यैव प्रतिपादनं वेदान्तसारे अस्माभिः दृष्टमस्ति। अध्यारोपः इति कृतः अस्ति, यस्य अपरं नाम अध्यासः अपि अस्ति। तस्मिन् विषये मया उक्तमासीत् यत् शङ्कराचार्येण अस्य परिभाषा बहु
उत्कृष्टा दत्ता अस्ति अतस्मिन् तद्बुद्धिरवभासोऽध्यासः अतस्मिन् तद्बुद्धि अवभासः अध्यासः अतत् इत्यत्र तत् बुद्धे अवभासः अवभासः अर्थात आभासः प्रतीति वास्तविकी नास्ति इति तर्हि अतस्मिन् तद्बुद्धि अवभासः अध्यासः यद्यपि शंकराचार्येण ब्रह्मसूत्रस्य व्याख्याक्रमे सर्वप्रथमम् अध्यासस्यैव विवरणं दत्तमस्ति परन्तु अध्यासस्य विवरणे तेन त्रयः चत्वारः वा परिभाषाः दत्ताः सन्ति तेन तत्र एषा परिभाषा सर्वोत्कृष्टा अस्ति तस्मिन् तद्बुद्धिरवभासोऽध्यासः इति अस्तु तर्हि इत्थमेव विपर्ययः भवति तर्हि विपर्ययः मिथ्या ज्ञानं भवति अतद्रूपं प्रतिष्ठं भवति अतएव प्रथमः प्रकारः यः अस्ति सः अस्ति विपर्ययः द्वितीयः अस्ति अशक्तिः अधुना शक्तीनां विवेचनम् अग्रे भविष्यति तदा अस्य स्पष्टीकरणं भविष्यति परन्तु शक्ति सामर्थ्यम् इति तर्हि सामर्थ्यस्य ज्ञानं यदा भवति सा एव तदेव ज्ञानं शक्तिः इति परन्तु अत्र उक्तमस्ति अशक्ति असामर्थ्यम् इत्थं विपर्यय अर्थात मिथ्या ज्ञानम् अशक्ति अर्थात असामर्थ्यं पुनश्च द्वौ प्रकारौ अग्रे स्तः तत्र अस्ति तुष्टिः सिद्धिश्च यदि वयं विचारयामः चतुर्षु मध्ये तर्हि द्वौ प्राक्तनौ विचारौ स्तः नकारात्मकरूपेण द्वौ अग्रे स्तः तत्र नकारात्मकता नास्ति तत्र सकारात्मकता वक्तुं शक्यते तर्हि तत्र सकारात्मक भावौ स्तः तुष्टिः सिद्धिश्च एतेषां सर्वेषां विवेचनम् अग्रे भविष्यति इत्थं चत्वारः ये प्रकाराः सन्ति ते बुद्धिसर्गरूपेण सन्ति बुद्ध्या एव ते प्रसूताः भवन्ति अतएव प्रत्ययसर्गरूपेण तेषां विवेचनं भवति बौद्धिक सर्गरूपेण तेषां विवेचनं जायते तत्र किं भवति गुणवैषम्यं भवति गुणाः विषमरूपेण तत्र विराजन्ते तेषां विमर्दः भवति विमर्दः अर्थात् परस्परम् एकः अन्यम् अभिभवितुम् इच्छति अहमेव उपरि भवेयम् इति विचारः तत्र भवति इत्थं गुणवैषम्य विमर्दात् तस्य च भेदास्तु 50 पुनः आहत्य एतेषां सर्वेषां 50 भेदाः जायन्ते अधुना के 50 भेदाः भवन्ति इति अग्रे विवेचितं भविष्यति परन्तु एतेषां चतुर्णां प्रकाराणामेव भेदाः इत्थं भविष्यन्ति अत्र अस्ति अग्रे अग्रिमा कारिका पंचविपर्यय भेदाः भवन्त्यशक्तिश्च करणवैकल्यात् 28 भेदाः तुष्टिः 9 अष्टधा सिद्धिः अत्र उक्तमस्ति यत् पंचविपर्यय भेदाः भवन्ति विपर्ययस्य पंचभेदाः भवन्ति अशक्तिश्च करणवैकल्यात् 28 भेदाः करणवैकल्यात् करणं किम् इन्द्रियं बारं अयं शब्दः आगतः अस्ति तर्हि इन्द्रियाणां वैकल्यात् इन्द्रियाणां विकलता भावात् अर्थात् इन्द्रियेषु यदि किंचित दोषः आगच्छति तत्र इन्द्रिय
वैकल्यम। यथा नेत्रयोः मध्ये मम दोषः आगतः अस्ति, अतः एव उपनेत्रं स्वीकरोमि। तर्हि तत्र नेत्रवैकल्यम्। इत्थं करणवैकल्यात् अशक्तिः च अष्टाविंशतिभेदाः, अशक्तेः अष्टाविंशतिभेदाः भवन्ति। पुनः अग्रे अस्ति तुष्टि नवधा अष्टधा सिद्धिः। नवधा तुष्टि भवति, नव प्रकारिका तुष्टि भवति, अष्ट प्रकारिका सिद्धिः भवति। इत्थं यदि वयं योजनं कुर्मः तदा किं भविष्यति? पञ्चविपर्ययभेदः अष्टाविंशतिभेदः अशक्तेः, तर्हि अष्टाविंशति पञ्च किं भविष्यति? 33, तर्हि 33 भविष्यति। पुनश्च नवधा तुष्टि, तर्हि 33 तत्र योजनं कुर्मः, नव एक नहीं द्विचत्वारिंशत् भविष्यति। तत्र अष्टधा सिद्धिः, तर्हि सिद्धीनाम् अष्टधा भेदः यः अस्ति तान् योजयामः, तर्हि भविष्यति 50। इत्थं बौद्धिक सर्गस्य प्रत्येक सर्गस्य अष्टाविंशतिः भेदाः भवन्ति। अष्टाविंशतिः नहीं 50 भेदाः भवन्ति। तत्र विपर्ययस्य 5, अशक्ते अष्टाविंशति, तुष्टे 9, सिद्धे च 8। इत्थम् आहत्य 50 भेदाः जायन्ते। अधुना विपर्ययः इति वस्तुतः योगदर्शने यथा उक्तमस्ति, क्लेशानां विवेचनम् अस्ति। अविद्यास्मिता रागद्वेषा विनिवेशा पञ्चक्लेशा। त एव क्लेशाः ये सन्ति त एव विपर्ययाः इति उक्ताः सन्ति। योगदर्शने तेषां नाम अस्ति अविद्या, अस्मिता, रागः, द्वेषः, अभिनिवेशश्च। तो सांख्यदर्शने एतेषां नामकरणं किमपि भिन्नम् अस्ति। एतेषां क्रमशः नामानि सन्ति तमः, मोहः, महामोहः, तामिश्रम्, अन्धतामिश्रम् च। तमः, मोहः, महामोहः, तामिश्रम्, अन्धतामिश्रम् च। अविद्या, अस्मिता, राग, द्वेष, अभिनिवेश। अनेन प्रकारेण पञ्च ये क्लेशाः योगदर्शने उक्ताः सन्ति त एव अत्र विपर्ययरूपेण सन्ति। तेषां नाम अत्र विपर्ययः अस्ति। पुनश्च तेषां नामकरणे अपि भेदः अस्ति, परन्तु विषयः प्रायः स एव अस्ति। इत्थं पञ्चविपर्ययभेदाः, विपर्ययस्य 5 भेदाः भवन्ति। अशक्ते अशक्ति, यथा उदाहरणम् अहं दत्तवान्। यदि करणवैकल्यात् भवति, अर्थात् इन्द्रियेषु यदि विकलता जायते, एकं श्लोकं स्मरामि, तानीन्द्रियाणि विकलानि तदेव नाम सा बुद्धिरप्रतिहता वचनं से। अयं श्लोकः अकस्मात् मम मनसि आगतः, कुतः अस्ति अधुना स्मर्यते। अस्तु, तर्हि तानि इन्द्रियाणि अविकलानि। तर्हि अत्र करणेषु यदि वैक्लव्यं जायते, विकलता जायते,
तदा तत्र दोषः जायते। तर्हि तस्मिन् इन्द्रिये अयं एषा आसक्ति। इत्थमेव इन्द्रियेषु अस्ति, करणेषु अस्ति। अतएव इत्थं बहुषु स्थानेषु विकलता भवितुम् अर्हति, दोषाः भवितुम् अर्हन्ति। अतएव 28 स्थानेषु इत्थं दोषाः जायन्ते। अतएव अशक्ति असामर्थ्यं यदस्ति तस्य 28 भेदाः भवन्ति। अग्रे तस्य विवेचनम् आगमिष्यति। पुनश्च अग्रे अस्ति तुष्टिः नवधा। तुष्टिः 9 प्रकारिका भवति। पुनश्च सिद्धि 8 प्रकारिका भवति। अनेन प्रकारेण योजनं कुर्मः तदा 50 भेदाः प्रत्यय सर्गस्य बौद्धिक सर्गस्य जायन्ते। अधुना अग्रे 48 कारिका अस्ति। अत्र किमस्ति? केवलं नामग्रहणमस्ति, पुनः तेषां विवेचनं भविष्यति। भेदस्तमसोऽष्टविधो मोहश्च दशविधो महामोहः तामिश्रोऽष्टादशधा तथा भवन्त्यन्ततामिश्रः। मया उल्लेखः कृतः एव यत् विपर्ययस्य 5 भेदाः भवन्ति, तमः मोहः महामोहः तामिश्रम् अन्ततामिश्रं च। अत्र इत्थं गणना नास्ति, परन्तु साक्षात् एकैकस्यापि कति भेदाः भवन्ति तस्य विवेचनमस्ति। परन्तु एतेषां 5 विपर्ययाणां तु नाम अत्र आगच्छति। तर्हि 5 विपर्ययेषु प्रथमः विपर्ययः अस्ति तमः। अत्र उक्तमस्ति भेदः तमसः 8 विधः। तमस् शब्दः अस्ति न, मनस् यथा भवति तस्य षष्ठी एकवचने मनसः भवति, तथैव तमस् इत्यस्य तमसः इति भवति। तर्हि भेदः तमसः 8 विधः। तमसः अर्थात तमः इति विपर्ययस्य यः प्रथमः भेदः अस्ति, यस्मिन् विषये योगदर्शने अविद्या इति शब्दस्य उल्लेखः अस्ति, तस्य 8विधत्वम् अस्ति। तमसः 8 प्रकाराः भवन्ति। मोहस्य च पुनश्च मोहस्यापि 8 एव भेदाः भवन्ति। तर्हि भेदस्तमसो 8 विधो मोहस्य च 10 विधो महामोहः। महामोहस्य भेदाः 10 भवन्ति। पुनः तामिश्रो 18धा। तामिश्रः यः भवति, तामिश्रः अर्थात् अन्धकारः। अन्धतामिश्रः अति गूढ घोर अंधकारः अन्धतामिश्रः। तर्हि तामिश्रः 18धा। 18 प्रकारकाः तामिश्र विपर्ययाः भवन्ति। तथा भवन्त्यन्धतामिश्राः। तथैव अन्धतामिश्राः अपि 18धा। इत्थम् 18 37 अभवत्। 10 विधः महामोहः, तर्हि 40 अभवत्। पुनश्च 8 तमः मोहः च तर्हि 16, तर्हि 40 तत्र योजनं वयं कुर्मः 16 इत्यस्य, तर्हि 62 भविष्यति। इत्थं विपर्ययस्य
द्विषष्टिः भेदाः भवन्ति 62। अधुना उपरि यदि पश्यामः 44 कारिकायाम् अस्ति यत् एषः प्रत्ययसर्ग विपर्यया शक्ति तुष्टि सिद्धाख्य गुणवैषम्य वर्धा तस्य च भेदास्तु 50। तस्य 50 भेदाः भवन्ति, परन्तु पुनः विपर्ययस्यापि केवलं विपर्ययस्य 62 भेदाः। कथं ते भेदाः भविष्यन्ति? तत्र उक्तमस्ति यत् भेदस्तमसो अष्टविधः। अष्टविधः तमसः भेदाः भवन्ति। तमः अष्टप्रकारकः भवति। मोहस्य च अर्थात् मोहः अपि अष्टप्रकारकः भवति। पुनश्च महामोहः 10विधः। महामोहस्य 10 भेदाः। मध्ये यः अपि आगतम् आसीत्। अग्रे अस्ति भेदस्तमसो अष्टविधो मोहस्य च 10विधः। मोहस्य च 10विधो महामोहः। पुनः एकवारं कथयामि। तमसः अष्टभेदः, अष्टभेदौ स्तः अष्टभेदाः, मोहस्य अष्टभेदाः, महामोहस्य 10 भेदाः। तामिश्रः 18। तामिश्रस्य 18 भेदाः। पुनश्च अन्धतामिश्रस्यापि 18 भेदाः। अनेन प्रकारेण आहत्य 62 भेदाः भवन्ति केवलं विपर्ययस्य। अधुना अग्रे भवामः। अर्थात् प्रारम्भे विपर्ययस्य 5 भेदाः। तर्हि 50 भेदानां परिगणने वृद्धिसर्गस्य 50 भेदानां परिगणने 5 भवन्ति विपर्ययस्य। 45 अन्येषां भविष्यन्ति, परन्तु यदि विपर्ययस्यापि वयं भेदं कुर्मः तर्हि विपर्ययस्य 62 भेदाः भवन्ति। स्वयं विपर्ययः 5 प्रकारकः अस्ति, परन्तु तेषाम् उपभेदाः कति सन्ति? तो 62 सन्ति। बहुत अग्रे भवामः। अधुना 49 कारिकायाम् अस्ति एकादशेन्द्रियपदाः सह बुद्धिपदैरशक्तिरुद्दिष्टा 17 पदा बुद्धेर्विपर्ययात् तुष्टिसिद्धीनाम्। अधुना उक्तमस्ति यत् 11 इन्द्रियपदाः भवन्ति। इन्द्रियाणां पदाः 11 इन्द्रियाणि सन्ति। तर्हि 11 इन्द्रियेषु यदि वैक्लव्यं जायते, किमपि कश्चित् दोषः आगच्छति, तर्हि इन्द्रियपदः अर्थात् वैक्लव्यं विकलता इति अस्ति। वधः न, वधः अर्थात् नाशः न, तत्र दोषः यः आगच्छति तस्य कृते वध इति शब्दः अस्ति। अस्ति, तत्र व नास्ति, रलव नास्ति। तर्हि एकादशेन्द्रियपदाः, 11 इन्द्रियाणां ये दोषाः भवन्ति ते 11 इन्द्रियपदाः भविष्यन्ति। यथा मया अधुनैव उक्तं, नेत्रयोः यदि दोषः आगच्छति तदा उपनेत्रस्य आवश्यकता भवति। कर्णयोः यदि वधः जायते तदा तदर्थं श्रवणयन्त्रस्य आवश्यकता भवति। इत्थम् 11 इन्द्रियेषु ये दोषाः भवन्ति ते 11 इन्द्रियपदाः इति। सः बुद्धि
बुद्धिबधै अशक्ति उद्दिष्टा इत्थमेव बुद्धिबधै सह अशक्ति उद्दिष्टा अशक्ति अपि तथैव भविष्यति अशक्ति विषये तु अस्ति कति भेदाः 28 भेदाः सन्ति तस्य परिगणना अग्रे भविष्यति सप्तदश एकादशेन्द्रियपदा सह बुद्धिबधै अशक्ति उद्दिष्टा एतैः सह अशक्ति उद्दिष्टा अस्ति अर्थात एकादशे इन्द्रियाणां यदा यः बधः अस्ति सः अशक्ति मध्ये अस्ति अशक्त्याः परिगणना करणीया अस्ति अशक्ते 28 भेदाः भवन्ति तत्र एकादश इन्द्रियेषु ये दोषाः भवन्ति ते एकादश अशक्ते निरूपणं तत्र अस्ति असामर्थ्यमेव अस्ति नेत्रयोः सम्यक् रूपेण वयं दर्शनं न कुर्मः तदा तत्र दोषः इत्थम् इन्द्रियबधः तत्र अस्ति तर्हि एकादशेन्द्रियबधः सह बुद्धिबधै अशक्ति उद्दिष्टा अत्र अशक्ते मध्ये एते एकादशेन्द्रियबधाः अग्रे अस्ति सप्तदश बधाः बुद्धेः सप्तदश बधाः सन्ति विवरणभागे दृश्यते अविपर्ययात् तुष्टिसिद्धीनां विपर्ययेषु ये विषयाः आगमिष्यन्ति पुनश्च तुष्टि मध्ये सिद्धि मध्ये च ये विपर्ययाः भविष्यन्ति ये बधाः भविष्यन्ति तेपि तत्र योजनीयाः भविष्यन्ति इत्थम् अशक्ति मध्ये केन प्रकारेण 28 जायते अस्य यदि परिगणनं कुर्मः अनया कारिकया तर्हि एकादशेन्द्रिय बधाः पुनः सप्तदश बधाः के भविष्यन्ति तर्हि विपर्ययः तुष्टि सिद्धि विपर्ययः 5 तेषु विपर्ययेषु बधाः भविष्यति तेषाम् अपि गणना तर्हि एकादश 5 अभवत् 16 पुनश्च तुष्टि 9 16 योजनं कुर्मः 9 तर्हि 25 अभवत् 25 अभवत् तदनन्तरं सिद्धयः सन्ति 8 तर्हि 25 इत्यत्र यदि योजनं कुर्मः तर्हि 28 भेदाः भविष्यन्ति न अधिकः भविष्यति तर्हि न भविष्यति महोदय एकवारं पश्यामः एकादश इन्द्रियबधाः तर्हि केन प्रकारेण भविष्यति एकादशेन्द्रियबधाः तर्हि एकादश तु एते भविष्यन्ति पुनश्च 9 भेदाः विपर्यय न योजयामः 9 भेदाः भविष्यन्ति तस्य तुष्टे माने तुष्टे विपरीततया एते भविष्यन्ति पुनश्च 8 विपरीततया सिद्धीनां भविष्यन्ति विपर्ययः तु विपरीत भावः अस्ति एव अशक्ति मध्ये तस्य विपरीतता तर्हि तु सकारात्मकता भविष्यति अतः एव विपर्ययस्य भेदः न भविष्यति अत्र किं भविष्यति एकादश इन्द्रियाणि यानि सन्ति तत्र यदि कश्चित् दोषः आगच्छति तथैव तुष्टि मध्ये यदि केचन दोषाः आगच्छन्ति
तथैव सिद्धि मध्ये यदि केषाञ्चन दोषाः आगच्छन्ति इत्थम् एकादश नव अष्ट च तर्हि एतेषां त्रिप्रकारकाणां यदि परिगणनां कुर्मः तदा तु अष्टाविंशतिः भविष्यत्येव। किम् एकादश इन्द्रियवधा, नव तुष्टीनां विपरीततया, अष्ट सिद्धीनां विपरीततया। अग्रे तेषां विवेचनम् अस्ति यत् एकादश इन्द्रियाणि अत्र अहं प्रेषयिष्याम्यपि, तत्र प्रत्ययसर्गस्य चार्ट् तत्र अस्ति। तत्र अशक्तेः विवेचनम् अस्ति यत् एकादशेन्द्रियवधा तत्र वाधिर्यं, प्रसुप्ति, अन्धता, उपजिघ्रिका, अजिघ्रता, मूकता, कुणिता, खांज्यम, गुदावर्त, क्लैव्यम, उन्मादः, एते एकादश दोषाः जायन्ते इन्द्रियेषु। तुष्टयः नवस्तन्ति तर्हि ते नव भविष्यन्ति। नवतुष्टयः सन्ति, अग्रे आगमिष्यति। प्रकृति उपादानं कालः भाग्यं, पंच शब्द स्पर्श रूप रस गंधा। एतेषु यदि दोषः आगमिष्यति तर्हि वयं कथयिष्यामः यत् नव तुष्टिषु दोषाः। इत्थं प्रकृति उपादानं कालः भाग्यं, पुनश्च पंच तन्मात्राणि यानि सन्ति शब्द स्पर्श रूप रस गंधा, तेषु यह दोषः भविष्यति तर्हि एते तुष्टि मध्ये दोषाः सन्ति, तेऽपि अशक्तयः एव सन्ति, असामर्थ्यमेव सन्ति। पुनश्च सिद्धयः अष्ट सन्ति। अष्टसिद्धीनां विवेचनम् अग्रे अस्ति। तत्र ऊह शब्द अध्ययनम् आध्यात्मिक दुःखनाश आदि भौतिक दुःखनाशक नाश आदि दैविक दुःखनाश सुहृत् प्राप्तिः दानं च, अस्य विवेचनम् अग्रे अस्ति। तर्हि एतेषाम् अष्ट भावानां विपरीततया या स्थितिः भविष्यति सा शक्ति। दानं सिद्धिः अस्ति, परन्तु दानस्य विपरीततया यदि भावः आगमिष्यति तर्हि तत्र तु असामर्थ्यमेव अस्ति, अशक्तिः एव अस्ति। यथा अध्ययनम् अस्ति, अध्ययनं सिद्धिः अस्ति, तर्हि अनध्ययनम् असिद्धिः भविष्यति, तर्हि अशक्तिः भविष्यति। इत्थम् एकादश इन्द्रियेषु यदि दोषाः सन्ति ते पुनश्च अत्र तुष्टिषु नवतुष्टिषु यदि नवतुष्टिषु यदि बाधा आगच्छति तदा एते नव, पुनश्च सिद्धि मध्ये अपि अष्ट सिद्धि मध्ये अपि यदि दोषाः आगच्छन्ति तदा तर्हि इत्थम् अष्ट, तर्हि एकादश नव अष्ट अष्ट एतेषां सर्वेषां मेलनं यदि कुर्मः तर्हि आहत्य संख्या भविष्यति अष्टाविंशतिः। अतएव अशक्तयः अष्टाविंशतिः। इत्थम् अष्टाविंशतिः अशक्तिः। एकादशेन्द्रियवधा बुद्धिवधैः अशक्ति बुद्धिष्ठा सप्तदश वधा बुद्धे विपर्यात् तुष्टि सिद्धीनाम्। इत्थम् एते सर्वे बुद्धे अवतु सन्ति। बुद्धे सर्ग यः अस्ति, बुद्धिसर्गस्य यत् विवेचनम् अस्ति तत्रैव एते विषयाः आगच्छन्ति, अतएव बुद्धेः कृते एते आगच्छन्ति। तर्हि इत्थं किम् अभवत्, अष्टाविंशतिः भेदाः भविष्यन्ति अशक्तेः। अग्रे
पंचाशत् कारिका अस्ति आध्यात्मिक्यश्चतस्रः प्रकृतुपादान काल भाग्याख्याः बाह्या विषयो परमात् पंचनव तुष्टयो अभिमताः। अस्य मनसि आसीत् यत् विपर्य अशक्ति तुष्टि सिद्धीनां सर्वेषां विवेचनं मध्ये भवेत्, परन्तु सम्भवतः न भविष्यति। भवतु अधुना तुष्टिनां विवेचनं नवतुष्टय। तत्र किमस्ति आध्यात्मिक्यश्चतस्रः प्रकृत्युपादान काल भाग्याख्या। प्रकृति उपादानं काल भाग्यं च एतानि चत्वारि तत्त्वानि यानि सन्ति तानि आध्यात्मिक तुष्टि मध्ये सन्ति। अर्थात् यदि वयं तुष्टे अपि भेदद्वयं कुर्मः तर्हि आध्यात्मिक तुष्टि अग्रे बाह्य तुष्टि। बाह्य तुष्टि मध्ये अस्ति शब्द शब्द तुष्टि, स्पर्श तुष्टि, रूप तुष्टि, रस तुष्टि, गंध तुष्टि। तर्हि अनेन प्रकारेण नव तुष्टयः भविष्यन्ति। तस्य विवेचनमस्ति आध्यात्मिक्यस्ततः प्रकृत्युपादान काल भाग्याख्या बाह्या विषयो परमात् पंचनव तुष्टयो अभिमताः। पंचनव एते चत्वारः पंच बाह्य तुष्टय येषाम् उल्लेखम् अहं कृतवान्। शब्द स्पर्श रूप रस गंध रूपेण तत्र पंच अस्ति। तर्हि पंच प्रकृति उपादानं कालः भाग्यं च इत्थं चत्वारः, तर्हि पंच पुनश्च चत्वारः मिलित्वा नव। तर्हि नव तुष्टयः भवन्ति। इदमपि भवेदेव। सिद्धिनां सिद्धयः अष्ट सन्ति। एक 50 कारिकायाम् अस्ति ऊह शब्दोध्ययनं दुःख विघातास्त्रयः सुहृत् प्राप्तिः दानं च सिद्धयोष्टौ सिद्धे पूर्वांकुशस्त्रिविधः। ऊह शब्दः अध्ययनं दुःख विघाता त्रय दुःख विघाता दुःखत्रय तस्य विघाता त्रय पुनश्च सुहृत् प्राप्ति मित्र संप्राप्ति पुनश्च दानम्। अनेन प्रकारेण अष्ट भावः भवति। अष्ट कथं भवत्? अभवत् शब्द ऊह शब्द अध्ययनम् आदि दैविकं दुःखम् आदि भौतिकं दुःखम् आध्यात्मिकं दुःखं तस्य तेषां सर्वेषां नाशः सिद्धिः अस्ति न। अतएव एतेषां नाशविषये पुनश्च दानम् असुहृत् प्राप्ति मित्र प्राप्ति इत्थम् अष्ट। पुनः एकवारम् ऊह अस्ति, शब्दः अस्ति, अध्ययनम् अस्ति, अग्रे गत्वा सुहृत् प्राप्तिः अस्ति, दानम् अस्ति। तर्हि पञ्च अभवत्। पुनश्च दुःखत्रयमस्ति, दुःखत्रयस्य विरोधी तत्त्वम् इत्थं त्रय। तर्हि आहत्य अष्ट अभवत्। अस्य विवेचनं पुनः श्वः अपि भविष्यति, परन्तु अत्र एकः शब्दः आगतः अस्ति ऊह इति। ऊहस्य कः अर्थः? तर्कः। तर्कः वितर्क। ऊहः तर्कः। ऊहस्य लेखः पातञ्जल महाभाष्ये अपि अस्ति। पञ्चप्रयोजने अस्ति। अवश्य व्याकरण ग्रन्थेषु कुत्र अस्ति? व्याकरणप्रयोजने वर्तते। ऊहस्य उल्लेखः तत्र अस्ति। रक्षो आगम
कथयतु, पूर्णं करोतु। रक्षोहागम लघु संदेहः। तत्र उ शब्दस्य उल्लेखः अस्ति। अस्तु, एतेषां पुनः श्वः विवेचनं कृत्वा तदनन्तरम् अस्य समाप्तिः भविष्यति अस्य प्रकरणस्य। अधुना यदि कोऽपि प्रश्नः स्यात्। वस्तुतः अत्र अधुना किमपि एतादृशः विषयः विवेचितः नास्ति, यस्य विवेचने वस्तुतः अत्र तु गणना अस्ति। अत एव केचन सांख्य इति शब्दस्य कथम् उत्पत्ति, संख्यायाः परिगणना सांख्यदर्शने सर्वत्रापि अस्ति। सर्वेषां तत्त्वानां तत्त्वस्य कति भेदाः, कस्य तत्त्वस्य कति भेदाः इति रूपेण तत्र सर्वत्रापि 25 तत्त्वानि एव तत्रापि एवमेव अस्ति। इत्थं संख्यायाः सर्वत्रापि कृता अस्ति। अत एव सांख्यदर्शनं सांख्यम् अधिककथ्यते। अद्य गुरवः अद्य गुरवः अद्य अस्पष्टमेव, अतः संख्या केवलम् अस्ति, एतेषां नामानि अस्ति, अतः अद्य विषयं बहु अस्पष्टम् अस्ति। तथापि श्वः किञ्चित् अस्यैव विवेचनं पुनः करिष्यामि, यत् केन प्रकारकेण 50 प्रकाराः बुद्धिसर्गस्य अभवन् इति। एकैकस्यापि बुद्धिसर्गस्य ये 4 भेदाः सन्ति, तस्यापि भिन्नतया भेदाः सन्ति। यथा विपर्ययस्यैव अस्माभिः प्राप्तमस्ति यत् 62 भेदाः। यदि तथापि कोऽपि प्रश्नः स्यात्। आचार्यः, आसक्तेः जो 28 भेदाः वर्तते, 11 इन्द्रियाः, पुनः 9 तुष्टयाः, 9 सिद्धीनां, तस्य विपरीत भेदाः। अष्टसिद्धीनाम् अहं पूर्वमेव उक्तवान् आसम् यत् 4 ये भेदाः सन्ति तेषु अशक्तिश्च, तत्र नकारात्मकता अस्ति। पुनश्च सिद्धि मध्ये तुष्टि मध्ये सकारात्मकता अस्ति। अत्र किम् अस्ति? विपर्ययः अस्ति यत् तत्र बधः स्यात्। तर्हि तुष्टयः 9 सन्ति, तत्र तु सकारात्मकता अस्ति। सिद्धीनां मध्ये सकारात्मकता अस्ति। अत एव तेषां विरोधी भावः, विपर्यय भावः। इन्द्रियेषु वैक्लव्यम्, पुनश्च 9 तुष्टिषु मध्ये 9 सिद्धिषु मध्ये च वैक्लव्यम्। इत्थं यदि परिगणनां कुर्मः तर्हि तदा 28 भेदाः भविष्यन्ति। समीचीनं। तत्र अशक्ति मध्ये तुष्टि न अतुष्टि, सिद्धि न असिद्धि। अनेन प्रकारेण गणना कर्तुं शक्यते। भवतु अधुना यदि अभवत् तर्हि भवेत्। आं महोदय। पाठः। आम्। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः
शान्तिः शान्तिः। सर्वेभ्यः नमो नमः। प्रणमामि आचार्याः। प्रणमामि आचार्य। प्रणमामि आचार्य। नमो नमः महोदय। नमो नमः महोदय। प्रणमामि आचार्य। किं पप्पू महोदय, हरि ओम्। आं महोदयः, नमो नमः। कथमस्ति? किञ्चित् परिवर्तनं जातम् नमो अस्ति। नमः। हाँ, दृष्टवान् किञ्चित्। किञ्चित् परिवर्तितः अस्मि अहम्। अच्छा, एवमस्ति, यथा भवान् यदा लिङ्गं प्रेषयति, आम्, यदा भवान् ततः बहिर्भविष्यति, भवान् आगच्छति बहिः, तर्हि सम्पूर्ण गोष्ठी समापनं भविष्यति। न केवलं स्वयं न। बहिर्भविष्यति चेत् न भविष्यति, गोष्ठी समाप्ति न भविष्यति। अधुना यदा अस्ति सर्वे एवं कृत्वा रेड कलर का अस्ति, एवं कृत्वा बहिर्गच्छन्ति जनाः, तर्हि भवान् यदा कृत्वा गच्छति तर्हि सर्वे बहिर्भविष्यन्ति। न तत्र एकाकी एव भवान् गच्छति। न तत्र यदि अहं करिष्यामि चेत् सर्वेषां कट् भविष्यति। स्वयं केवलं सर्वेषां बैक् करोमि न, तत्र दूरवाण्यां भवति एकः बटन् भवति बैक् कृते, ततः बहिर्भविष्यामि चेत् केवलं अहमेव भविष्यामि, सर्वेषां न भविष्यति। हाँ, किन्तु यथा दृष्टं मया तत्रापि न भवति। यदा कोऽपि कट् कृत्वा ततः गच्छति, होस्ट् भवति यः, तस्यां परिस्थितौ अपि सर्वेषां कट् न भवति। अहमपि दृष्टवान् अस्मि, यदा कुत्रापि भवान् गच्छति तथापि कट् न भवति। न भवति, यतोहि यदा आरम्भं भवति, न अन्तिमे काले अहं पृच्छामि यदा गोष्ठी समापनम् अस्ति। यथा इदानीमेव अहं प्रयत्नं करोमि, इदानीम् अहं कट् करोमि, अनन्तरं पश्यामि यत् भवन्तः भवन्ति वा न भवन्ति। इदानीमेव करोमि, भवन्तः भवन्तु अत्रैव, अहं शीघ्रम् आगच्छन् अस्मि। नमो नमः।